ॐ रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगं शशिशुद्धसुधाहि मधामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगं कनकाब्जविभूषितभूतिभवं भवभावविभसितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगं भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलाधिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगं मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगं परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकनिधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगं सुरमौलिमणिद्युति शुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वती पादयुगं गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगं त्रिसन्ध्यं यो जपे नित्यं जले वापि स्थले स्थितः पाठमात्राद् भवेत् प्राज्ञो ब्रह्मनिष्ठ पुनः पुनः ब्रह्मनिष्ठ पुनः पुनः।